नमात्सधस्थात् सनः पुरुषति दुर्गाणि विश्वाक्षामत्तेव अतिदुरितात्यज्ञः प्रत्नोषिकमेटिक अध्वरेषु धनाच्च होता नभ्यच्च सत्सि स्वाञ्चाग्नेतनवं पिप्रयस्वास्मभ्यञ्च सौभगमागितस्व गोभिरजुष्टमिगिजोषिक्तन्तवेन्द्र विष्णु ऋणसन्तरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इहमादयन्तां त्वं कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् त्वं महादेव्यै च विद्महे सिंहवाहिन्यै च धीमहि तन्नो महामारी प्रचोदयात् त्वं महादेव्यै च विद्महे उग्ररूपै च धीमहि तन्नो महाकाली प्रचोदयात् महाकालिकादेव्यै स्वाहा कालिकादेव्यै इदं नमः जातवेदशेष नवाम सोममराति यतोनितः तिवेदः सरः पुरुषति दुर्गाणि विश्वानारे वसन्तं दुरितात्यज्ञः तामग्निवर्णां तवसात्मनन्तीं वैरोदनीं कर्मफले सजुष्टा दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः।